श्री गणपत्यथर्वशीर्षम, जिसे गणपति अथर्वशीर्ष भी कहा जाता है, महर्षि अथर्वा द्वारा रचित एक अत्यंत प्रसिद्ध और शक्तिशाली स्तोत्र है। यह स्तोत्र विशेष रूप से भगवान गणेश की पूजा और आराधना के लिए संहिताबद्ध किया गया है। इसमें भगवान गणेश की महिमा, उनके दिव्य शक्तियों और उनके रूपों का विस्तार से वर्णन किया गया है। इस स्तोत्र का पाठ व्यक्ति को मानसिक शांति, समृद्धि और विघ्नों से मुक्ति प्रदान करने में सहायक होता है। यह स्तोत्र विघ्नों को नष्ट करने के लिए अत्यंत प्रभावी है, विशेषकर किसी कार्य की शुरुआत में। नियमित रूप से इस स्तोत्र का पाठ करने से मानसिक शांति और सुख की प्राप्ति होती है। यह स्तोत्र जीवन के सभी प्रकार के कष्टों और बाधाओं को दूर करने में सहायक है। जो व्यक्ति श्रद्धा और विश्वास के साथ इस स्तोत्र का पाठ करते हैं, उन्हें धन, समृद्धि और सुख शांति की प्राप्ति होती है। इस स्तोत्र का जाप आत्मिक उन्नति और मानसिक संतुलन के लिए अत्यंत लाभकारी है। श्री गणपति अथर्वशीर्ष का पाठ करने से न केवल विघ्नों का नाश होता है, बल्कि यह जीवन को शांति और समृद्धि से भर देता है। यह स्तोत्र भगवान गणेश के प्रति भक्ति और श्रद्धा का सर्वोत्तम मार्ग है। श्री गणेशाय नमः। ॐ भद्रं कर्णेभिः शृणुयाम देवा, भद्रं पश्येमाक्षभिर्यजत्राः, स्त्रिरङ्गैस्तुष्टुवांसस्तनुभिः विषेम देवहितं यदायुः। ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति न पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। ॐ तन्मामवतु तद्वक्तारमवतु, अवतु माम् अवतु वक्तारम्। ॐ शान्ति शान्ति शान्ति। उपनिषद। हरि ओं नमस्ते गणपतये, त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं ब्रह्मासि, त्वं साक्षादात्मासि नित्यम्। ऋतं वच्मि सत्यं वच्मि, अवत्वमं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधारत्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मया, त्वं नन्दमयस्त्वं ब्रह्ममया, त्वं सच्चिदानन्दद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदिदं तत्त्वो जायते, सर्वजगदिदं तत्त्वस्तिष्ठते, सर्वजगदिदं त्वयि लयमेष्यति, सर्वजगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीता, त्वं अवस्थात्रयातीता, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वां योगिनां ध्यायति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्सुवः। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरार्धेन्दुलसितं तारेण रुद्धम् एतत्त्वमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तरूपं बिन्दुत्तरूपं नादसन्धानं संहिता सन्धिशैष्या गणेशविद्या गणकृषि निश्चिगायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात्। एकदन्तं चतुरस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शोपकर्णं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् अविर्भूतं च सृष्ट्याद् प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगि योगिनां वर। नमो व्रातपते नमो गणपते नमः प्रथमपते नमस्तेऽस्तु लम्बोदर एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतदपूर्वशीर्षे योदिते स ब्रह्मभूयाय कल्पते स सर्वतः सुखमेधते स सर्वतः सुखमेधते स सर्वविघ्नेर्न बाध्यते स पञ्चमहापापात्प्रमुच्यते। सायं ध्यानो दिवसकृतं पापं नाशयते, प्रातर्यानो रात्रिकृतं पापं नाशयते। सायं प्रातः प्रयुञ्जानो अपापो भवति, सर्वत्राध्यानो अविघ्नो भवति, सर्वार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षमशिष्याय देयं यो यदि मोद्दास्यति स पापीयान् भवते। सहस्रावर्तनात् यं यं काममधीते तं तमनेन साधयेत्। अनेन गणपतिमभिषिञ्चते वाग्मी भवति, तामनश्नन् जपति स विद्यावान् भवति, स यो यशोवान् भवति। इति तद्वाक्यं ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचन। यो दूर्वाङ्कुरैर्वर्जति स वैश्रवणोपमो भवति, यो लज्जैर्यजति स यशोवान् भवति, स मेधावान् भवति। यो मोदकस्रवणेन जयति स वाञ्छितफलप्राप्नोति। यः साजसमिद्भिर्यजति स सर्वं लभते, स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यग्राहयित्व्यां सूर्यवर्चस्वी भवति। सर्वग्रहे महानद्यां प्रतिमां सन्निद्धो वा जप्त्वा सिद्धमन्त्रो भवति। महाविद्वान् प्रमुच्यते, महादोषात् प्रमुच्यते, महापापात् प्रमुच्यते, स सर्वविद्भवति, स सर्वविद्भवति। एवं वेद इत्युपनिषत्। ॐ सहनाववतो सहनो भुनक्तो सह वीर्यकरवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ भद्रं कर्णेभिः शृणुयाम देवा। ॐ भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांसस्तनूभिः व्यशेम देवहितं यदायुः। ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति न पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्तिः। इति श्रीगणपति अथर्वशीर्ष समाप्तम्।